ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ वैश्रवणाय स्वाहा। ॐ श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं वित्तेश्वराय नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः। श्री सूक्तम्। हरि ओम्। हिरण्यवर्णां हरिणीं सुवर्णः रजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपभये श्रीर्मा देवी जूषतां कांसोस्मिता हिरण्यप्राकारां
मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपेतु मां देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपःसृजन्तु स्निग्धानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदुं आवह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्युष्वान् विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुह्यादाजमन्वहम् सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत् फलश्रुति पद्मानने पद्म उरु पद्माक्षि पद्मसम्भवे तन्मे भजसि पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदाय गोदाय धनधाय महाधने धनमे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलाताक्षि विश्वप्रिये विष्णुमनोनुकुले त्वत्पादपद्ममयि सन्निधत्सव पुत्रं पौत्रं धनं धान्यं हस्यश्वादिगवैरथं प्रजानां भवसि माता आयुष्मतं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेयं सोमं पिबतु रुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसीजनीलये सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूते करिप्रसीद मह्यम विष्णुपत्नीं क्षमां देवी माधवीं माधवप्रियां लक्ष्मीप्रियसखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नः लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमाश्यमारोग्यमाभिधात् शोभमानं मह्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्। श्रीवेङ्कटेशस्तोत्रम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्ण केशवो गरुडोध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवोस्तुतो हरिः श्रीनरसिंहो महासिंह सूत्रकारः पुरातनः
रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधि सर्वभूतानां भयकृद भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्दिष्टतमं लोके तत्तत् प्राप्नोत्य संशया ऐश्वर्यं राजसन्मानं भुक्ति मुक्ति फलप्रदं विष्णोर्लोकेकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यं प्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्द त्यक्त्वा वैकुण्ठमुत्ततं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याण अद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीकृष्णार्पणमस्तु। श्री स्वामी समर्थ महा आद्य शंकराचार्य कृत कनकधारा स्तोत्र। अंगं हरे पुलकभूषणमाश्रयन्ति भ्रुवाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिल विभूतिर्पाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विदति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुर्करेव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रम दान दक्षामनन्द हेतुरधिकं मुरविद्विषोऽपि ईशन्निषदतु मयि क्षणमीक्षणार्ध दभिन्दी वरोदर सहोदरमिन्दिराय अमिलिताक्षमधिगम्य मुद्रा मुकुन्द माननन्द कन्द मनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिनेकपक्ष्मनेत्रम् भूते भवेन्मम भुजङ्गशयाङ्गनाय बाह्यन्तरे मधुजित श्रीतकौस्तमेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलाललाया कालाम्बुदाली ललितो रसिकैट भारेर्धारार्धरे स्फुरितया तडिदङ्गनेव मातु समस्त जगतां महनीय मर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभानि मधुमाथिनि मन्मथेन मय्या पतेत तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकाय दद्यात् दयानुपवनो द्रविणम्बुधारा मस्मिन्न किञ्चन विहङ्ग शिशो विशन्ने दुष्कर्म धर्ममपणीय चिराय दूरम् नारायण प्रणयनि नयनाम्बुवाः इष्टविशिष्टमयतोऽपि यया दयार्द द्रष्टा त्रिविष्टपदं सुलभं लभन्ते दृष्टि प्रहष्ट कमलोदरदीप्तिरेष्यम् पिष्टि कृपिष्ट मम पुष्करविष्टराय गिरदेवितेति गरुडध्वज सुन्दरेति शाकम्भरीति शशिशेखर वल्लभेति सृष्टि स्थिति प्रलय किलेषु संस्थिताय तस्यै नमः श्रीभुवनैक गुरुस्तुरुण्ये श्रुते नमस्तु शुभकर्म फलप्रसूते रक्ते नमस्तु रमणीय गुणार्णवाये शक्ते नमस्तु शतप्रतनिकेतनाय पुष्टे नमस्तु पुरुषोत्तम वल्लभाय नमस्तु नालिक विभाननाय नमस्तु दुग्धादधि जन्मभूते नमस्तु सोमामृत सोदराय नमस्तु नारायण वल्लभाय संपत्कारिणि सकलेन्द्रिय नन्दनानि साम्राज्यदान निरतानि सुरोरुहाक्षि त्वदवन्दनानि दुरिताहरणोद्यतानि मामेव मातरणिशं कलयन्तु मान्ये यत्कटाक्ष समुपासना विधि
सेवकस्य सकलार्थसम्पदाः सन्तनोति भग्नागमानसै स्वाम् मुरारी हृदयेश्वरी भजे सरसीजनिलये सरोजहस्ते धवलतामाशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनमुतीकरे प्रसिद्ध मह्यम् दिग्धस्तिभिः कनककुम्भसुखावसुष्ट स्वर्वाहिनी विमलचारा जलप्लुताङ्गिम् प्रातर्ममामि जगतां जननीं शेष लोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वम् करुणापुरतरङ्गितैर्पाङ्गे अवलोक्य माम किञ्चनाम प्रथमम् पात्रम् कृतिमम् दयाया स्तुवन्ति ते स्तुतिभिरौभिरन्वहम् त्रैमरी त्रिभुवनमातरम् नमामम् गुणाधिका गुरुतर भाग्यभाजिन्नु भवन्ति ते भुवि बुधभक्तिशाया स्वर्णधारा स्तोत्रम् यश्चङ्कराचार्य निर्मितम् त्रिसन्ध्यम् या पठेन् नित्यम् सुकुबेर समो भवेत्। श्री स्वामी समर्थ।